ॐ कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ त्रिंशोऽध्यायः। राजोवाच ततो महाभागवता उद्धवे निर्गते वना द्वारवत्यां किं करोत् भगवान् भूतभावनः। ब्रह्मशापोपसंसृष्टे स्वाकुले यावदर्षभः। प्रेयसीं सर्वनेत्राणां तनुं सा कथमत्यजत्। प्रत्याकृष्टुं नयनमबला यत्र लग्नं न शेकुः। कर्णाविष्टं न सरति ततो यस्सतामात्मलग्नम्। यावत् श्रीर्वाचां जनयति रतिं किं नु मानं कवीनाम्। दृष्ट्वा जिष्णोर्युधिरथगतं तच्च तत्साम्यमीयुः। ऋषिरुवाच दिवि भुव्यन्तरिक्षे च महोत्पातान् समुत्थितान्। दृष्ट्वा सीनां सुधर्मायां कृष्णा प्राह यदूनिदाम्। एते घोरा महोत्पाता द्वारवत्यां यमकेतवः। मुहूर्तमपि न स्थेयामत्र नो यदुपुङ्गवा। स्त्रियो बालाश्च वृद्धाश्च सङ्घोद्धारं व्रजन्त्वितः। वयं प्रभासं यास्यामो यत्र प्रत्यक्सरस्वती। तत्राविषिज्य शुचया उपोष्य सुसमाहिता। देवता पूजयिष्यामः स्नपनालेपनार्हणैः। ब्राह्मणांस्तु महाभागान् कृतस्वस्ति जनावया। गोवो हिरण्यवासोभिर्गजास्वारथविष्मभिः। विधिदेशाय रेष्टगनो मङ्गलाय नमोत्तमा। देवद्विजगवां पूजा भूतेषु परमो भवः। इति सर्वे समाकर्ण्य यदुवृद्धा मधुद्विषः। तथेति नवभिरुत्तीर्य प्रभासं प्रययुरथैः। तस्मिन् भगवतादिष्टं यदु देवेन यादवा। चक्रुः परमया भक्त्या सर्वश्रेयोपवृङ्गिता। तदा तस्मिन् महापान पपुर्मैरेयकं मधो। दिष्टविभ्रंसि तथियो यद्रवैर्बृष्यति मतिः। महापानाभिमत्तानां वीराणां दृप्तचेतसा। कृष्णमायाविमूढानां संघर्षसु महानभूत। युधो क्रोधसन्दब्धा वीलायामाततायिनः।
धनुर्भिरसिभिर्भल्लैर्गदाभिस्तोमरष्टिभिः वत्तत्पत्ताकैरथकुञ्जरादिभिः खरोष्ठगोभिर्महिषैर्नरैरपि मिथः समेत्यास्वतरैः सुदुर्मदान्यः चरैर्ददभिरिवाद्विपावने प्रद्युम्न साम्बो युधिरूढमत्सराव क्रूरभुजावनिरुद्ध सात्यकी सुभद्र संग्रामजितौ सुदारुणौ गदौ सुमित्रासुरथौ समीयतुः अन्ये च ये वै निषठोल्मुखादया सहस्रजिच्छतजिदभानुमुख्या अन्योन्यमासाद्य मदान्धकारिता जगनुर्मुकुन्देन विमोहिता वृषा दासारवृष्ण्यन्धकभोज सात्वता मध्वरबुधा माधुरसूरसेना विसर्जना कुकुरा कुन्तयश्चामिथस्ततस्तेथ विसृज्य सौहृदा पुत्रा अयोध्यान पितृभिर्भ्रातृभिश्च स्वश्रीयदौहित्र पितृभ्यमातुलै मित्राणि मित्रेषु हृदा सुहृद्भिर्ज्ञाति द्वाज्ञातय एव मूढा सरेषु क्षीयमाणेषु भज्यमानेषु धनवसु शस्त्रेषु क्षीयमाणेषु मुष्टिभिर्जह्नुरिरका सा वज्रकल्पा ह्यभवन् परिघा मुष्टिना भृता जग्नुद्विषस्तैः कृष्णेन वार्यमाणा स्तुतं च ते प्रत्यनीकं मन्यमाना बलभद्रं च मोहिता हन्तुं कृतधियो राजन्नापन्ना आततायिनः अथ तावपि संक्रुद्धा उद्यम्या कुरु नन्दना हेरकामुष्टिपरिघौ चरन्तौ जग्नतुर्युधि ब्रह्मशापोपसृष्टानां कृष्णमायावृतात्मना स्पर्धा क्रोधाक्षयं निन्ये वैणवोऽग्निर्यथा वना एवं नष्टेषु सर्वेषु कुलेषु स्वेषु केशवः अवतारितो भुवो भारा इति मेनेव शेषितः
वेलायां योगमास्थाय पौरुषा तत्याज लोकं मानुष्यं संयोज्यात्मानमात्मनि रामनिर्याणमालोक्य भगवान् देवकी सुतः दशसादाधरोपस्थे तूष्णे मासाद्य पिप्पला बिभ्रचतुर्भुजं रूपं राजिष्णो प्रभया स्वया दिशवितिमिराः कुरवन विधूमा इव पावकः श्रीवत्साङ्गमघनश्यामं तप्तहाटकवर्चसा कौसेयाम्बरयुग्मेन परिवीतं सुमङ्गला सुन्दरस्मितवक्त्राब्जं नीलकुन्तलमण्डिता पुण्डरीकाभिरामां स्फुरन्मकरकुण्डला कटिसूत्रा ब्रह्मसूत्रा किरीटा कटकाङ्गदै हारनोपुरमुद्राभि कौस्तुभेन विराजिता वनमाला परिताङ्गां मूर्तिमदभिर्निजायुधै कृत्वा दक्षिणे पादामासीनं पङ्कजारुणा मुसलावशेषाय खण्डाकृते सुरलुब्धकूजरा मृगास्याकारं तच्चरणं विव्याधा मृगशङ्कया चतुर्भुजं तं पुरुषं दृष्ट्वा साकृतकिल्बिषः भीतापपात शिरसा पादयोरसुरद्विषः अजानता कृतमिदं पापेन मधुसूदना क्षन्तुमर्हसि पापस्य उत्तमश्लोकमेनघा यस्यानुस्मरणं नृणामज्ञानध्वान्तनाशना वदन्ति तस्य ते विष्णु मया साधु कृतं प्रभो तन्मासो जहि वैकुण्ठा पाप्मानं मृगलोब्धका यथा पुनरहं त्वेवं न कुर्यां सदतिक्रमा यस्यात्मयोगरचितं न विदुर्विरिञ्चो रुद्रादयोस्य तनया पतयो गिरां ये त्वन्मायया पिहितदृष्टय एतदञ्जा किं तस्य ते वयमसद्गतयो गृणीमः श्री भगवानुवाच मा भैर्जरे त्वमुत्तिष्ठा काम एष कृतो हि मे याहि त्वं मदनुज्ञाता स्वर्गं सुकृतिनां पदा इत्यादिष्टो भगवता कृष्णेनेच्छा सदीरिणा
भद्रे परिक्रम्य तं नत्वा विमानेन दिवं ययौ दारुका कृष्णपदवी मनविच्छन्नधिगम्यता वायुं तुलसिका मोदामागरायाभिमुखं ययौ तं तत्तिग्माद्युभिरायुधैर्वृतं यस्वत्थमूले कृतकेतनं पथे स्नेहाप्लुतात्मा निपपातपादयोरथादवप्लुत्य सवास्पलोचनः अपश्यतस्त्वच्चरणाम्बुजं प्रभो दृष्टिः प्रणष्टा तमसे प्रविष्टा दिशो न जाने न लभे च शान्तिं यथा निशायामुडुपे प्रणष्टे इति ब्रुवति सूते वै रथो गरुडलाञ्छनैः समुत्पपात राजेन्द्रा सास्वध्वज उदीक्षितः तमन्वगच्छन् दिव्यानि विष्णो प्रहरणानि च तेनातिविस्मितात्मानं सूतमाह जनार्दनः गच्छद्वारवतीं सूता ज्ञातीनां निधनं मिथः संघर्षणस्य निर्याणं बन्धुभ्यो ब्रूहि मद्दशा द्वारकायां च न स्थेयं भवद्भिश्च स्वबन्धुभिः मया जक्तां यदुपुरीं समुद्रा प्लावयिष्यति स्वं सम्परिग्रहं सर्वे आदाय पितरौ च नः अर्जुनेनाविता सर्वम् इन्द्रप्रस्थं गमिष्यथा त्वं तु मद्धर्ममासाय ज्ञाननिष्ठ उपेक्षकः मनमाया रचनामेता विज्ञायोपशमं व्रजा इत्युक्तस्तं परिक्रम्य नमस्कृत्य पुनः पुनः तत्पादशीष्ण्युपाधाय दुर्मना प्रययौ पुरी स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे 300 अथैकत्रिंशोऽध्यायः श्रीशुक उवाच अथ तत्रागमद ब्रह्मा भवान्या च समं भवः महेन्द्र प्रमुखा देवा मुनया सा प्रजेश्वरा पितरा सिद्ध गन्धर्वा विद्याधर महोरगा चारणायक्ष रक्षांसे किन्नराप्सरसोद्दुजा दृष्टुकामा भगवतो निर्याणां परमो सुखा गायन्तश्च गृह्णन्तश्च शौरे कर्माणि जन्म च
पुष्पवर्षाणि विमाना बलिभिर्नभः कुर्वन्तः संकुलं राजन् भक्त्या परमया युताः भगवान् पितामहः बीजा विभूतिरात्मनो विभुः स्वीयोज्यात्मनिजात्मानं पद्मने तेऽन्यमीलयत् लोकाभिरामं स्वतनुं धारणा ध्यानमङ्गला योगधारणया अग्नेया दग्ध्वा धामा विशस्वका दिवि दुन्दुभयो नेदुः पेतो सुमनसश्चखात् सत्यं धर्मो धृतिर्भूमे कीर्ति श्रीश्चानुतं ययुः देवादयो ब्रह्ममुख्या नाभिसन्तं स्वधामनि अभिज्ञाता गतिं कृष्णं ददृशुश्चाति विस्मिता सौदामन्या यदाकाशे यान्त्या हित्वा ब्रह्मण्डला गतिर्न लक्ष्यते मर्ते तथा कृष्णस्य दैवतै ब्रह्मरुद्रादयस्थितो दृष्ट्वा योगगतिं हरे विस्मितास्तां प्रशंसन्ता स्वं समलोकं ययुस्तदा राजनपरस्य तनुभृजननाप्ययेहा माया विडम्बनमवे यथा नटस्या दृष्ट्वात्मनेदमनुवेश्य विहृत्य चान्ते संहृत्य चात्ममहिमोपरता स आस्ते मर्त्येन यो गुरुसुतं यमलोकनीतं त्वां चानय चरणदा परमाश्रदग्धा कान्तकमपि समसावनीशा किं स्वावनेश्वर नयन् मृगयुं सदेहा तथाप्यशेषा स्थितिसम्भवाप्ययेष्वनन्यहेतुर्यदशेषशक्तिधृक् नेच्छत प्रणीतो वपुरात्र शेषितामर्त्येन किं स्वास्थगतिं प्रदर्शयन् एतां प्रादरुत्थाय कृष्णस्य पदवीं पराम् प्रयता कीर्तयेद् भक्त्या तामेवाप्नोत्यनुत्तमाम् दारुको द्वारकामेत्या वसुदेवोग्रसेनयो पतित्वा चरणावस्थ न्यसिञ्च कृष्णविच्युतः
प्रयामास निधनं वृष्णीनां कृष्णसो नृप तच्छ्रुत्वोद्विग्नहृदया जना शोका विमूर्छिता तत्र स्मत्वरिता जगमो कृष्णविश्लेषविह्वला व्यसवासीरते यत्र ज्ञातयो घ्नन्त आनना देवकी रोहिणी चैव वसुदेव तथा सुतौ कृष्णरामावपश्यन्ता शूकार्ता विजः स्मृते प्राणाजा विजहुस्तत्रा भगवद्विरहातुरा उपगुह्या पतिस्ताता चित्ता मारुरोः स्त्रियः रामपत्न्यश्च तद्देयावपगुह्याग्निमाविशा वसुदेवपत्न्यस्तदगात्रं प्रद्युम्नानेन हरेष्णुषा कृष्णपत्न्यो विसन्नग्ने रुक्मिण्याद्यास्तदात्मिका अर्जुना प्रेयसा सख्यो कृष्णस्य विरहातुरः आत्मानं सान्त्वयामास कृष्णगीतैः सदुक्तिभिः मन्दो नाम नष्टगोत्राणामर्जुन साम्परायिका हतानां कारयामास यथा वदनुपूर्वशः द्वारकां हरिणा त्यक्तां समुद्रोप्लावयच्छणा वर्जयित्वा महाराजा श्रीमद्भगवदालय नित्यं सन्निहितस्तत्र भगवान् मधुसूदनः स्मृत्याशेषा शुभहरं सर्वमङ्गलमङ्गला श्रीबालवृद्धानादाय हतशेषान् धनञ्जयः इन्द्रप्रस्थं समावेश्य वज्रं तत्राभ्यशेषयत् सत्त्वा श्वेतपदं राजन्नर्जुना ते पितामहः त्वां तो वंशधरं कृत्वा जगमो सर्वे महापथा य एतद्देवदेवस्य विष्णुकर्माणि जन्म च कीर्तये श्रद्धयामर्त्या सर्वपापैः प्रमुच्यते इत्थमहरेर्भगवतो रुचिरावतारा वीर्याणि बालचरितानि च सन्तमानि अन्यत्र चेह च श्रुतानि गृह्णान्मनुष्यो भक्तिं परं परमहंसगतौ लभेत स्वस्ति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां
एकादशस्कन्धे 31ोऽध्यायः। हरिः ओं तत्सत्। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय बोलिए भागवत भगवान की।